जय सोमनाथ। सर्वेभ्यो नमो नमः। पूर्णता गौरवाय इति ध्येयवाक्यम् अनुसृत्य पूर्णतां प्रति गच्छन् श्री सोमनाथ संस्कृत विश्वविद्यालयः विविधान् शैक्षिकान् उपक्रमान् विदधाति। तेषु अन्यतमः उपक्रमः वर्तते शास्त्रपरिचय प्रकल्पः इति। अस्मिन् प्रकल्पे वयं विविधानां शास्त्राणां सामान्यं परिचयं कारयिष्यामः। तत्र साहित्यशास्त्रस्य परिचय प्रकल्पे अहं ललित पटेलः भवतां सर्वेषां हार्दं स्वागतं करोमि। मम विषयः वर्तते अलङ्कारशास्त्रस्य नामकरणम्, उद्भवः, विकासः च। तत्र चिन्तनीयाः विषयाः, विचारबिन्दवः एते सन्ति। किं नाम शास्त्रं? किं नाम अलङ्कारशास्त्रं? किमर्थम् इदं शास्त्रम् अलङ्कारशास्त्रं कथ्यते? तथा च किमर्थम् इदं शास्त्रं काव्यशास्त्रं कथ्यते? किमर्थं साहित्यशास्त्रम् उच्यते? तथा च किमर्थं क्रियाकल्पः इति कथ्यते? एवञ्च कथं काव्यशास्त्रस्य उद्भवः जातः, एवञ्च कथं काव्यशास्त्रस्य विकासः जातः, एतेषां बिन्दूनां वयं विचारम् अस्मिन् पाठे करिष्यामः। तत्र आदौ किं नाम शास्त्रम् इति चिन्तयिष्यामः। तर्हि शास धातोः ष्ट्रन् प्रत्ययपूर्वकं शास्त्रशब्दः निष्पन्नः भवति। अस्य शास्त्रशब्दस्य व्युत्पत्तिद्वयं, शासनात् शास्त्रं तथा च शंसनात् शास्त्रम् इति। शास्त्रं मनुष्याय कर्तव्यस्य अकर्तव्यस्य उपदेशं करोति, असत्कर्म निवृत्त्यर्थं च आदेशं करोति। अतः एव शास्त्रम् उच्यते। शास्त्रम् अर्थात् मानवानाम् आचारोपदेशकः ग्रन्थः। अस्मिन् अर्थे वेदाः, स्मृतयः, पुराणानि, मीमांसा इत्यादीनि शास्त्राणि सुप्रसिद्धानि सन्ति। द्वितीयः प्रश्नः समुद्भवति, किं नाम अलङ्कारशास्त्रम्? तर्हि मित्राणि, काव्यस्य मुख्यं प्रयोजनं वर्तते रसास्वादनं वा सद्यः परनिवृत्तिः इति। एवञ्च कर्तव्यस्य अकर्तव्यस्य उपदेशः वा कान्तासम्मिततयोपदेशः इति तु गौणं प्रयोजनं वर्तते। अतः शासनात् शास्त्रम् इति व्युत्पत्त्या काव्यं शास्त्रं न कथ्यते। तर्हि कथम् अलङ्कारशास्त्रं, तर्हि कथं काव्यशास्त्रं कथ्यते? इदं शास्त्रं कथं भवति? तर्हि तत्र चिन्त्यते चेत् ब्रह्मवत् विधिप्रतिषेधरहितस्य गूढतत्त्वस्य प्रतिपादनात् शंसनात् शास्त्रम् इति व्युत्पत्त्या इदं शास्त्रम् अलङ्कारशास्त्रम् उच्यते। यथा वेदान्ते रहस्यमयं ज्ञानं भवति, तथैव अपि अलङ्कारशास्त्रे अपि रसादीनां गूढतत्त्वानां प्रतिपादनं भवति। अतः इदं शास्त्रम् अपि शंसनात् शास्त्रम् इति व्युत्पत्त्या शास्त्रं कथ्यते। किमर्थम् अलङ्कारशास्त्रम् उच्यते? तर्हि आदौ अलङ्कारशब्दस्य व्युत्पत्त्यार्थं पश्यामः। अलम् अव्ययसहित क्रू धातोः घय प्रत्ययपूर्वकम् अलङ्कार शब्दः निष्पन्नः भवति। अलङ्कार शब्दस्य सामान्यः अर्थः भवति आभूषणं, भूषणं, मण्डनं वा। यथा आभूषणैः, भूषणैः वा शरीरस्य शोभावृद्धिः भवति, तथैव काव्यालङ्कारैः, काव्यगत शब्दालङ्कारैः, अर्थालङ्कारैः च काव्यस्य शोभावृद्धिः भवति। अतः अलङ्कारशब्दः शब्दालङ्कारवाचकः, अर्थालङ्कारवाचकः च।
वस्तुतः अलङ्कारशास्त्रस्य बीजं तु वेदेषु निहितं वर्तते। कालक्रमेण रामायणादयः ग्रन्थाः विरचिताः। तेषु ग्रन्थेषु अलङ्काराणां स्वाभाविकः सहजः प्रयोगः कविभिः कृतः। कविभिः नाटकेषु रूपकेषु अपि अलङ्काराणां प्राचुर्येण प्रयोगः कृतः। एतेषाम् अलङ्काराणां लक्षणम् एतादृशं भवति अथवा अत्र एषः अलङ्कारः इति विचारः यत्र क्रियते तद् अलङ्कारशास्त्रम् इति वक्तुं शक्यते। पुनश्च किमर्थम् इदं शास्त्रम् अलङ्कारशास्त्रम् इति चिन्तनं कुर्मः चेत् केचन विषयाः अस्माकं समक्षम् आगच्छन्ति। तत्र एकः विषयः वर्तते, काव्यालङ्कार इति शीर्षकात् इदं शास्त्रम् अलङ्कारशास्त्रम्। अलङ्काराणां काव्ये प्राधान्यं भवति इति ये आचार्याः प्रतिपादयन्ति तेषां मतानुसारम् इदं शास्त्रं काव्यालङ्कारशास्त्रम् इति। अतः तेषां ग्रन्थानां शीर्षकमपि काव्यालङ्कारः इति वर्तते। यथा भामहस्य ग्रन्थः काव्यालङ्कारः, रुद्रटस्य ग्रन्थः अपि काव्यालङ्कारः, वामनाचार्यस्य ग्रन्थः अपि काव्यालङ्कारसूत्रवृत्तिः। एवं प्रकारेण ग्रन्थस्य शीर्षकेषु वा अलङ्कारशब्दस्य प्रयोगात् इदं शास्त्रम् अलङ्कारशास्त्रम् इति कथ्यते। द्वितीयः बिन्दुः अत्र वर्तते, सौन्दर्येण अपि इदं शास्त्रम् अलङ्कारशास्त्रं। कथं? तर्हि अलङ्कारशब्दः सौन्दर्यार्थबोधकः। वामनाचार्येण एकं सूत्रं दत्तम् अस्ति, सौन्दर्यम् अलङ्कारः। तेन सूत्रेण काव्यालङ्कारशब्दः सौन्दर्यार्थबोधकः तेन प्रतिपादितम्। अन्ये आचार्याः अपि सौन्दर्यदायकान् धर्मान् अलङ्कार इति नाम्ना व्यवह्रियन्ते। उक्तं च काव्यशोभाकरान् धर्मान् अलङ्कारान् प्रचक्षते इति। अतः काव्यशोभाकराः ये रसः, गुणः, रीतिः, वृत्तिः, अलङ्कारः इत्यादीनि तत्त्वानि सन्ति, तानि सर्वाणि अपि काव्ये शोभाकराणि तत्त्वानि भवन्ति। अतः शोभाकराः एते सर्वे अपि धर्माः व्यापकदृष्ट्या अलङ्कारः इति तेषां मतं वर्तते। अतः काव्यालङ्कारशब्दस्य अर्थः अपि सौन्दर्यम् इति भवति। किन्तु काव्य अलङ्कारग्रन्थेषु न केवलम् अलङ्काराणां वर्णनं, किन्तु ये सौन्दर्यदायकाः धर्माः सन्ति, गुणः, रीतिः, अलङ्कारादयः, तेषां सर्वेषाम् अपि प्रतिपादनं काव्यालङ्कारग्रन्थेषु भवति। किन्तु सौन्दर्यबोधकत्वात् इदं शास्त्रम् अलङ्कारशास्त्रम् अपि कथ्यते। केषाञ्चन आचार्याणां मतानुसारं क्षत्रियन्यायेन इदं शास्त्रम् अलङ्कारशास्त्रं कथ्यते। यथा कश्चन एकः समूहः सत्रीधारिणः समूहः आगच्छति, तदा जनाः व्यवहारं कुर्वन्ति, क्षत्रियः यान्ति इति। तत्र केचन क्षत्रियधारिणः न भवन्ति, किन्तु प्राधान्येन सर्वे जनाः समूहे क्षत्रियधारिणः सन्ति। अतः प्राधान्येन व्यपदेशाः भवन्ति इति न्यायेन क्षत्रियः यान्ति इति प्रयोगः क्रियते। तथैव काव्ये रसः, गुणः, रीतिः, अलङ्कारः, ध्वनिः, वक्रोक्तिः इत्यादीनि सर्वाणि तत्त्वानि भवन्ति।
किन्तु अलङ्काराणां प्रामुख्यं भवति इति न्यायेन इदं शास्त्रम् अपि अलङ्कारशास्त्रम्, अतः छत्रीन्यायेन इदं शास्त्रम् अलङ्कारशास्त्रम् इति वक्तुं शक्यते। मित्राणि, अस्माभिः एतद् अवलोकितं किमर्थम् इदम् अलङ्कारशास्त्रम्। इदानीम् अग्रे इदं शास्त्रं काव्यशास्त्रम् अपि उच्यते। तर्हि किमर्थं काव्यशास्त्रम्? तर्हि सर्वप्रथमं किं नाम काव्यं? तर्हि कवेः कर्म अथवा कवेः भावः काव्यम् उच्यते। काव्यं कीदृशं भवति इति चर्चा यत्र भवति तद् काव्यशास्त्रं कथ्यते। काव्यशास्त्रस्य प्रयोगः अथर्ववेदे अस्ति। पश्य देवस्य काव्यं न ममार न जीर्यति। अस्मिन् मन्त्रांशे काव्यशब्दः प्रयुक्तः। अयं शब्दः अत्र चातुर्यवाचकः वेदवाचकः च अस्ति। संस्कृते वस्तुतः सर्वमपि वाङ्मयं काव्यम् उच्यते। गद्यं भवतु वा पद्यं भवतु, सर्वमपि साहित्यं वाङ्मयं काव्यम्। अतः वेदाः प्रथमं काव्यं, रामायणम् आदिकाव्यम्, एवं सर्वमपि गद्यमयं पद्यमयं काव्यम् उच्यते। एकादशशताब्द्याम् अलङ्कारशास्त्रस्य कृते काव्यशास्त्र शब्दस्य प्रयोगः सरस्वतीकण्ठाभरणकारेण भोजदेवेन कृतः। तस्य मतानुसारं विधिनिषेधरूपः कर्तव्योपदेशः काव्यस्य मुख्यं प्रयोजनं वर्तते। मित्राणि, अत्र अवधानं कुर्वन्तु। मुख्यं प्रयोजनं तु सद्यः परनिवृत्तिः इति केचन आचार्याः वदन्ति, किन्तु भोजदेवस्य मतानुसारं कर्तव्यस्य अकर्तव्यस्य च उपदेशः अर्थात् कान्तासंहितयोपदेशः काव्यस्य मुख्यं प्रयोजनम्। अतः शासनात् शास्त्रम् इति व्युत्पत्त्या इदं शास्त्रं काव्यशास्त्रं कथ्यते इति भोजदेवस्य मतं वर्तते। किन्तु राजशेखरस्य मतानुसारं 14 विद्यास्थानानि सन्ति। तत्र 15 विद्यास्थानं काव्यम् इति उक्तं च काव्यमीमांसायां सकलविद्यास्थानैकायतं 15 काव्यं विद्यास्थानम्, अर्थात् सर्वासां विद्यानाम् एकस्मिन् एव स्थाने मेलनं भवति, तद् स्थानं काव्यं कथ्यते। काव्ये सर्वाः विद्याः समाविष्टाः भवन्ति। किमर्थं काव्यं सकलविद्यानां समागम स्थानं? काव्यं किमर्थं सकलविद्यानां समागम स्थानं कथ्यते? अस्य उत्तरं राजशेखरः ददाति। काव्यं गद्यपद्यमयं तथा हितोपदेशकं भवति। सर्वाणि शास्त्राणि प्रति काव्यं धावति। काव्ये सकलशास्त्राणां निरूपणं भवति। एतादृशस्य काव्यस्य निरूपकं शास्त्रं काव्यशास्त्रम् उच्यते। अतः इदं शास्त्रम् अलङ्कारशास्त्रं काव्यशास्त्रमपि कथ्यते। एवम् अस्माभिः अवलोकितं किमर्थम् अलङ्कारशास्त्रं, किमर्थं च एतद् काव्यशास्त्रम्। इदानीम् अग्रे एतद् शास्त्रं साहित्यशास्त्रमपि उच्यते। तर्हि किमर्थं साहित्यशास्त्रं कथ्यते? तर्हि तत्र उक्तं हितेन सहितं सहितं कथ्यते। तस्य सहितस्य भावः साहित्यं कथ्यते। अर्थात् लोकहितं यत्र निहितं भवति तद् साहित्यम् उच्यते। भामहस्य काव्यालङ्कारग्रन्थे शब्दार्थौ सहितौ काव्यम् इति उक्तं वर्तते। अस्मिन् काव्यलक्षणे शब्दार्थयोः सहितत्वम् आवश्यकम् इत्यस्य बीजं वर्तते। भामहाचार्यस्य काव्यलक्षणे
साहित्यशब्दस्य प्रयोगः अस्पष्टः किन्तु बीजरूपः दृश्यते। अतः तेन अत्र निर्देशः कृतः शब्दार्थौ सहितौ काव्यम् इति, अर्थात् शब्दार्थयोः सहितत्वं काव्यम् उच्यते। तथैव एकादशशताब्द्याम् अलङ्कार सर्वस्वकाररुय्यकस्य साहित्यमीमांसा नामकः ग्रन्थः रचितः। तत्र अपि साहित्यशब्दस्य उल्लेखः वर्तते, किन्तु अयं शब्दः कदा प्रसिद्धः जातः अधिकरूपेण, तर्हि चतुर्दशशताब्द्यां कविराजविश्वनाथेन साहित्यदर्पण नामकः ग्रन्थः रचितः। तस्मात् आरभ्य अयं शब्दः अधिकः प्रचलितः अभवत्। पुनः राजशेखरः अपि कथयति, पंचमी साहित्यविद्या इति। चतस्रः विद्याः भवन्ति, आन्वीक्षिकी, त्रयी, वार्ता, दण्डनीति च। पंचमी साहित्यविद्या अस्ति इति राजशेखरस्य कथनम्। साहित्यविद्या चतस्रूणां विद्यानाम् अपि निस्सन्देहः सारः वर्तते, किन्तु साहित्यशब्दस्य सुन्दरं स्पष्टं च अभिप्रायं कुन्तकः प्रदर्शयति। कथं? तर्हि तस्य एका कारिका वर्तते। साहित्यम् अनयोः शोभाशालितां प्रति काप्य असौ अन्यूना अनतिरिक्तत्व मनोहारिण्य अवस्थितिः। अर्थात् शब्दः अर्थं प्रति, अर्थः च शब्दं प्रति, तौ द्वौ मनोहरतया पूरकौ शातम्, अन्यूनौ अनतिरिक्तौ च शाताम्, तादृशी एव अवस्थितिः साहित्यम् उच्यते। अर्थात् शब्दार्थयोः परस्परं स्पर्धा स्यात्, अहम् अहमिकया। शब्दस्य शब्दैः सह, अर्थस्य अर्थैः सह स्पर्धा स्यात्। कस्य अपि एकस्य न्यूनता न स्यात्, वा कस्य अपि एकस्य उत्कर्षः अपि न स्यात्। तर्हि तादृशं शब्दार्थयोः संयोजनं साहित्यं कथ्यते। इतोपि तस्य चिन्तनं कुर्मः चेत् एवं वक्तुं शक्यते यत् काव्यस्य शोभायाः कृते पूर्णः समर्थः शब्दः अर्थः च यत्र मनोहरतया स्थाप्यते तद् साहित्यं कथ्यते। एवं इदं शास्त्रं साहित्यशास्त्रम् अपि उच्यते। मित्राणि, अस्माभिः एतत् शास्त्रं केन केन नाम्ना प्रसिद्धम् अस्ति इति अवलोकितं। तत्र अलङ्कारशास्त्रं, काव्यशास्त्रं, काव्यालङ्कारः, साहित्यशास्त्रं, साहित्यविद्या इति अभिधानैः इदं शास्त्रं प्रचलितम् अस्ति इति अस्माभिः अवलोकितं। किन्तु अस्य शास्त्रस्य कृते अन्यः एकः शब्दः अपि प्रसिद्धः वर्तते। कः सः शब्दः? तर्हि सः शब्दः वर्तते क्रियाकल्पः। इदं शास्त्रं क्रियाकल्पः इति नाम्ना अपि प्रसिद्धम् अस्ति। किमर्थं क्रियाकल्पः? तर्हि तस्य चिन्तनम् इदानीं कुर्मः। वस्तुतः इदं नाम कदाचित् सर्वाधिकं प्राचीनम् अस्ति। क्रियाकल्पशब्दस्य निर्देशः वात्सायनस्य कामसूत्रे 64 कलासु वर्तते। तत्र अयं शब्दः काव्यक्रियाकल्प इति रूपेण वर्तते। 64 कलासु एकं नाम वर्तते
क्रियाकल्प तत्र काव्यक्रियाकल्प इति पूर्णं नाम वर्तते अस्य। एवञ्च ललितविस्तर नामके बौद्धग्रन्थे अपि अस्य शब्दस्य प्रयोगः वर्तते। ततोपि टीकाकारः जयमङ्गलार्कः अपि क्रियाकल्प इति शब्दस्य व्याख्यानं करोति। तस्य मतानुसारं क्रियाकल्प इति काव्यकरणविधिः काव्यालङ्कारः इत्यर्थः। अर्थात् क्रियाकल्प शब्दस्य अर्थः भवति काव्यकरणविधिः अथवा काव्यालङ्कारः। एवं क्रियाकल्प शब्दस्य अर्थः काव्यालङ्कारार्थे प्रयुक्तः। अयं शब्दः काव्यालङ्कारार्थे प्रयुक्तः एवञ्च अलङ्कारशास्त्रार्थे प्रयुक्तः इति सिद्धं भवति। रामायणे अपि क्रियाकल्पविद् शब्दः प्रयुक्तः। उत्तरकाण्डे श्लोकांशः वर्तते क्रियाकल्पविदश्चैव तथा काव्यविदो जनाः इति। अस्मिन् श्लोकांशे क्रियाकल्पविद् इति शब्दः प्रयुक्तः इति अवलोकयितुं वयं शक्नुमः। एवं प्रकारेण इदं शास्त्रं साहित्यशास्त्रम्, अलङ्कारशास्त्रं, काव्यशास्त्रं, काव्यालङ्कार, साहित्यविद्या, क्रियाकल्प इति नाम्ना प्रसिद्धं जातं। तद् अस्माभिः अवलोकितं। किन्तु इदानीम् अन्यदपि चिन्त्यं वर्तते। अस्य अलङ्कारशास्त्रस्य वा काव्यशास्त्रस्य उद्भवः कथं जातः तस्य चिन्तनं वयम् इदानीं करिष्यामः। साहित्यशास्त्रे काव्यशास्त्रस्य उद्भवविषये राजशेखरेण काव्यमीमांसायाम् एका आख्यायिका पौराणिकशैल्या प्रदत्ता वर्तते। तस्याः उल्लेखः अत्र आवश्यकः। तद् यथा भगवान् श्रीकण्ठः शिवः काव्यविद्यायाः उपदेशं परमेष्ठी वैकुण्ठादिभ्यः चतुष्षष्टिभ्यः शिष्येभ्यः कृतवान्। तत्र प्रथमः शिष्यः ब्रह्मदेवः आसीत्। पुनश्च सः ब्रह्मदेवः स्वेच्छया तस्याः काव्यविद्यायाः उपदेशं स्वस्य अयोनिजेभ्यः शिष्येभ्यः कृतवान्। तेषु शिष्येषु सरस्वतीपुत्रः काव्यपुरुषः अपि आसीत्। ब्रह्मदेवः तं काव्यपुरुषं लोकत्रये काव्यविद्यायाः प्रचारं कर्तुम् आदिष्टवान्। सः काव्यपुरुषः 18 भागेषु काव्यविद्यायाः उपदेशं सहस्राक्षादि काव्यविद्या स्नातकेभ्यः कृतवान्। सहस्रादयः अर्थात इंद्रादयः भिन्नं भिन्नं अधिकरणम् अथवा भिन्नं भिन्नं भागं रचितवन्तः। एवं इयं विद्या 18 भागेषु विभक्ता जाता। अर्थात इयं काव्यविद्याः विच्छिन्नाः जाताः। तासां काव्यविद्यानां संक्षिप्तविषयाः अस्मिन् काव्यमीमांसा ग्रन्थे विवेचिताः वर्तन्ते। एवं काव्यशास्त्रस्य उद्भवविषये एका पौराणिकशैल्या आख्यायिका काव्यमीमांसा ग्रन्थे राजशेखरेण उक्ता वर्तते। एषा तु आख्यायिका आसीत्। तत्र किं सत्यं किम् असत्यं वयं न जानीमः, किन्तु काव्यानां समीक्षकं शास्त्रं काव्यशास्त्रं कथ्यते। लक्षणकृतशास्त्रम् अलङ्कारशास्त्रं वा साहित्यशास्त्रं कथ्यते। काव्यशास्त्रे तेषां सर्वेषां तत्त्वानां निरूपणं भवति। येषां तत्त्वानां काव्ये भावदृष्ट्या सौन्दर्यदृष्ट्या रचनादृष्ट्या च महत्त्वं भवति। रसः, अलङ्कारः, ध्वनिः, रीतिः, वक्रोक्तिः,
गुणाः दोषाः च इति तत्त्वानि काव्ये महत्त्वपूर्णानि सन्ति। अतः एतेषां तत्त्वानां निरूपणं यस्मिन् शास्त्रे वर्तते तद् शास्त्रं काव्यशास्त्रं कथ्यते। अनेन ज्ञायते यत् काव्यशास्त्रस्य प्रेरकानि तत्त्वानि काव्यानि। काव्यानि अवलोक्य एव, काव्यानि दृष्ट्वा एव काव्यशास्त्रस्य प्रवृत्तिः आरब्धा इति तु सर्वविदितं, तत्र नास्ति संशयः। अतः काव्यानि दृष्ट्वा, काव्यानाम् अवलोकनं कृत्वा तत्र कानि तत्त्वानि सन्ति ये काव्ये शोभावृद्धिं कुर्वन्ति, तेषां लक्षणं कथं भवति इति सर्वं विचिन्त्य काव्यशास्त्रस्य उद्भवः जातः। वेदाः सर्वविद्यानां मूलरूपाः वर्तन्ते इति तु परम्परा अस्माकम्। अतः काव्यशास्त्रस्य बीजं वेदेषु निहितं वर्तते। वेदेषु अलङ्काराणां प्रयोगः अवलोक्यते। तथैव वेदस्य भाष्यरूपाः वेदाङ्गग्रन्थाः सन्ति। तेषु ग्रन्थेषु अपि उपमादि अलङ्काराणां प्राचुर्येण प्रयोगः दृश्यते। निरुक्ते अपि उपमावाचकशब्दानां निरुक्ति प्रदत्ता वर्तते। एवं प्रकारेण वेदेभ्यः एव काव्यशास्त्रस्य उद्भवः जातः इति वक्तुं शक्यते। तस्य एकम् उदाहरणं पश्यामः। अत्र एकः मन्त्रः लिखितः वर्तते। द्वा सुपर्णा सयुजा सखाया समानं वृक्षं परिषस्व जाते तयोरन्यः पिम्पलं स्वादु अत्ति अनस्नन्यो अभिचाकसीति इति। अस्मिन् मन्त्रे दर्शनशास्त्रस्य तत्त्वानां रूपकालङ्कारमाध्यमेन निरूपणं वर्तते। रूपकालङ्कारम् अतिरिच्य अस्मिन् मन्त्रे अनुप्रास, विभावना, विशेषोक्ति इत्यादयः अलङ्काराः अपि सन्ति। एवमेव वेदाङ्गसाहित्ये अपि शास्त्रकारैः अलङ्काराणां निरूपणं कृतं वर्तते। एवं अलङ्कारशास्त्रस्य उद्भवः प्राचीनकालादेव जातः। किन्तु शास्त्रीयनिरूपणस्य प्रारम्भः तु भरतमुनितः अभवत्। भरतात् आरभ्य आधुनिककालपर्यन्तम् अस्य शास्त्रस्य प्रवाहः निरन्तरं प्रवहन् अस्ति। एतस्मिन् कालावधौ केचन मुख्यग्रन्थाः आचार्यैः विरचिताः सन्ति। तेषां नामोल्लेखपूर्वकं वयं परिचयं करिष्यामः। भरतमुनेः ग्रन्थः वर्तते नाट्यशास्त्रम्। नाट्यशास्त्रे 38 वा 37 अध्यायाः सन्ति। मुख्यतया अस्मिन् ग्रन्थे रसविवेचनं तथा च नाट्यशास्त्रीयतत्त्वानां विवेचनं वर्तते। एवञ्च अस्मिन् ग्रन्थे 10 अलङ्काराणां, 10 गुणानां, 10 दोषाणां च निरूपणं कृतं वर्तते। अयं ग्रन्थः अलङ्कारशास्त्रस्य बीजरूपः वर्तते। अनन्तरम् अस्य बीजस्य विस्तृतिः जाता। एवञ्च इदं बीजं वृक्षरूपेण जातं। ततः भामहस्य ग्रन्थः अस्ति काव्यालङ्कारः। काव्यालङ्कारे 6 परिच्छेदाः वर्तन्ते। अस्मिन् ग्रन्थे काव्यप्रयोजनं, काव्यहेतुः, अलङ्काराणां
दोषाणाम् एवञ्च अन्ते शब्दशुद्धिविचारः अपि कृतः। अयं मौलिकग्रन्थः वर्तते भामहस्य। एवञ्च तदनु उद्भटः, दण्डी, रुद्रटः इत्यादयः आचार्याः जाताः। तैः आचार्यैः अपि काव्यालङ्कारग्रन्थाः रचिताः। उद्भटस्य ग्रन्थः वर्तते भामह विवरणम् इति। भामहस्य काव्यालङ्कारस्य टीकारूपः अयं ग्रन्थः। तथैव दण्डी महोदयस्य ग्रन्थः वर्तते काव्यादर्शः। रुद्रटस्य ग्रन्थः वर्तते काव्यालङ्कारः। ततः महत्वपूर्णः एकः अन्यतमः ग्रन्थः वर्तते काव्यालङ्कारसूत्रवृत्तिः इति। अयं ग्रन्थः वामनाचार्यविरचितः वर्तते। रीतिरात्मा काव्यस्य इति उक्त्वा काव्यस्य प्रधानभूतं तत्त्वं वर्तते रीतिः। रीतिः काव्यस्य आत्मा इति वामनस्य कथनं वर्तते। काव्यालङ्कार सूत्रवृत्तौ रीतिभेदानाम् अपि विवेचनं वामनाचार्येण कृतं वर्तते। एवञ्च अन्ते पंचमे अध्याये कविसमयः तथा च काव्यशुद्धिः इत्यनयोः विषययोः अपि चर्चा वामनाचार्येण कृता वर्तते। अनन्तरं काव्यशास्त्रस्य विकासे अन्यतमः महत्वपूर्णः ग्रन्थः वर्तते ध्वन्यालोकः। आनन्दवर्धनरचितः अयं ग्रन्थः ध्वनेः प्रतिपादनं करोति। किं नाम ध्वनिः, ध्वनेः स्वरूपं कीदृशं भवति, ध्वनेः के प्रकाराः भवन्ति, एतेषां सर्वेषां विचारः अस्मिन् ग्रन्थे कृतः। अस्य ग्रन्थस्य एकः महत्वपूर्णः टीकाग्रन्थः अपि वर्तते अभिनवगुप्तस्य लोचनटीका इति। तेन ध्वनितत्त्वं काव्यस्य प्रधानभूतं तत्त्वम् इति साहित्यशास्त्रे प्रतिष्ठितम्। अनन्तरं काव्यमीमांसा नामकः राजशेखरस्य अन्यतमः ग्रन्थः वर्तते। अस्मिन् ग्रन्थे 18 अध्यायाः वर्तन्ते। तत्र अपि विशिष्टशैल्या काव्यशास्त्रीयतत्त्वानां प्रतिपादनं राजशेखरेण कृतं वर्तते। आचार्यकुन्तकः वक्रोक्तिजीवितम् इति ग्रन्थं रचितवान्। तत्र वक्रोक्तेः स्वरूपं, वक्रोक्तेः लक्षणं, वक्रोक्तेः भेदाः इति विषयाः निरूपिताः वर्तन्ते। धनञ्जयस्य 10 रूपक नामके ग्रन्थे नाट्यशास्त्रीयतत्त्वानां संकलनं कृत्वा सम्यक् विवेचनं कृतं वर्तते। सर्वेषामपि नाट्यतत्त्वानाम् अस्मिन् ग्रन्थे निरूपणं वर्तते। क्षेमेन्द्रस्य औचित्यविचारचर्चा इति ग्रन्थः। अस्मिन् ग्रन्थे काव्यस्य कृते किम् उचितं किं च अनुचितम् इति विचारः कृतः वर्तते। ध्वनिखण्डनं कर्तुं महिमभट्टेन व्यक्तिविवेकनामकः ग्रन्थः रचितः। ध्वनिलक्षणदोषाः एवञ्च ध्वनिखण्डनं कृत्वा महिमभट्टः ध्वनेः अन्तर्भावम् अनुमाने करोति। तस्य शास्त्रीयं विवेचनम् अस्मिन् ग्रन्थे प्रौढभाषया कृतं वर्तते।
अनन्तरं मम्मटस्य काव्यप्रकाशः ग्रन्थः आगच्छति। प्रायः 11 शताब्द्याम् अयं ग्रन्थः रचितः। मम्मटः सरस्वत्याः अवतारः, वाग्देवता अवतारः इति उच्यते। काव्यप्रकाशस्य स्थानं काव्यशास्त्रे आदरपूर्णं महत्त्वपूर्णं च वर्तते। काव्यप्रकाशानन्तरं प्रसिद्धः ग्रन्थः वर्तते साहित्यदर्पणः। साहित्यदर्पणे 10 परिच्छेदाः सन्ति। 10 परिच्छेदेषु काव्यशास्त्रीय नाट्यशास्त्रीय तत्त्वानां सुन्दरं विवेचनं विश्वनाथेन कृतं वर्तते। एवं प्रकारेण नाट्यतत्त्वानां काव्यशास्त्रीयतत्त्वानां निरूपणं विविधेषु ग्रन्थेषु विविधैः आचार्यैः भिन्नभिन्नशैल्या कृतं वर्तते। प्रत्येकस्मिन् ग्रन्थे स्वस्य वैशिष्ट्यं दरीदृश्यते। अतिरिच्य केचन अन्ये ग्रन्थाः अपि रचिताः। तत्र केचन ग्रन्थाः अत्र मया निर्दिश्यते, यथा हेमचन्द्राचार्यस्य काव्यानुशासनं। हेमचन्द्राचार्यः गुजरातस्य एकः लब्धप्रतिष्ठितः आचार्यः। तेन काव्यशास्त्रस्य काव्यानुशासन इति ग्रन्थः रचितः। तस्य 2 शिष्यौ आस्तां, रामचन्द्रगुणचन्द्रौ। तयोः ग्रन्थः वर्तते नाट्यदर्पणम् इति। एवञ्च रुय्यकस्य ग्रन्थः अलङ्कारसर्वस्वम् इति। तथैव जयदेवस्य चन्द्रालोकः इति ग्रन्थः। अस्मिन् ग्रन्थे शताधिक अलङ्काराणां निरूपणं वर्तते। तथैव अप्पय्यदीक्षितस्य कुवलयानन्दः, जगन्नाथस्य रसगङ्गाधरः अपि काव्यशास्त्रस्य अन्यतमः महत्त्वपूर्णः च ग्रन्थः वर्तते। एवं भरतात् आरभ्य जगन्नाथपर्यन्तं काव्यशास्त्रस्य साहित्यशास्त्रस्य विकासपरम्परा वर्तते। आधुनिककाले अपि केचन आचार्याः लक्षणग्रन्थान् रचितवन्तः। ते अपि महत्त्वपूर्णाः सन्ति। तत्रापि नूतनं तत्त्वं वर्तते। यथा गिरिधरलालः व्यासः अस्ति, तस्य ग्रन्थः अभिनवकाव्यप्रकाशः। रेवाप्रसादद्विवेदीवर्यः इदानीं काश्यां निवसति, तस्य ग्रन्थः काव्यालङ्कारकारिका। ब्रह्मानन्दशर्मणः काव्यसत्यालोकः इति ग्रन्थः। शिवजी उपाध्याय महोदयस्य साहित्यसन्दर्भः। शङ्करदेव अवतरे महोदयस्य अभिनवकाव्यशास्त्रं। राधावल्लभत्रिपाठिवर्यस्य अभिनवकाव्यालङ्कारसूत्रम्। अभिराजराजेन्द्रमिश्रवर्यस्य अभिराजयशोभूषणम्। एवञ्च कृष्णमाधवझा महोदयस्य अलङ्कारविद्योतनम् इत्यादयः ग्रन्थाः आधुनिक आचार्यैः रचिताः सन्ति। तत्र आधुनिकमपि चिन्तनं वर्तते, पारम्परिकम् अपि चिन्तनं वर्तते। एवं प्रकारेण भरतमुनेः आरभ्य आधुनिककालपर्यन्तम् एषा काव्यशास्त्रपरम्परा वैविध्यं विकासं च प्राप्य अद्यापि नित्यनूतनतया प्रवाहिता वर्तते। अनेन अस्य शास्त्रस्य विपुलता विशालता अपि ज्ञायते। एवम् अस्माभिः अद्य अलङ्कारशास्त्रस्य नामकरणविषये एवञ्च अलङ्कारशास्त्रस्य उद्भवविकासविषये विस्तरेण चर्चा कृता। भवन्तः ध्यानेन श्रुतवन्तः, अतः सर्वे अपि धन्यवादार्हाः। सर्वेभ्यः धन्यवादाः। जयतु संस्कृतं, जयतु सोमनाथः।